पुत्रशोकार्दितं पाप विसज्ञं पदिदं भुवि विवेष्टमानमुद्वीक्ष्य सैक्ष्वागमिदमब्रवीत्। पापं कृत्वेव किमिदं मम संसृत्य संस्रवं शेषे क्षिदितले सन्नक स्थित्यां साधुं त्वमर्हसि। आहुः सत्यं हि परमं धर्मं धर्मविदो जनाः सत्यमाश्रित्य हि मह्यं त्वं च धर्मप्रचोदितः। संसृत्य शैब्यः श्येनाय स्वां तनुं जगदीपतिः प्रदाय पक्षिणे राजा जगामगदिमुत्तमाम्। तथा ह्यलर्कस्तेजस्वी ब्राह्मणे वेदपारगे याच्यमानस्वके नेत्रे उद्यत्याभिमनाददौ। सदिदां तु पदिः स्वल्पां मर्यादां सत्यमन्वितः सत्यानुरोधा समये वेलां स्वां नादिवर्तते। सत्यमेकपदं ब्रह्म सत्ये धर्मप्रतिष्ठितः सत्यमेवाक्षया वेदा सत्येनावाप्यते परम्। सत्यं समनुवर्तस्व यदि धर्मे दृढा मतिः सवरः सबलो मेस्तु वरदो ह्यसि सत्तमम्। स्वधर्मस्याभिकामार्थं मम चैवाभिचोदनात् प्रव्राजय सुदं रामं त्रिः खलु त्वं ब्रवीम्यहम्। समयं च ममार्येमं यदि त्वं न करिष्यसि अग्रदस्ते परित्यक्ता परित्यक्ष्यामि जीवितम्। एवं प्रचोदितो राजा कैकेय्या निर्विशङ्कया नाशगत्पाशमुन्मोक्तुं बलिरिन्द्रकृतं यथा। उद्भ्रान्तहृदयश्चापि विवर्णावदनाभवत् स धुर्यो वै परिस्पन्दन् युगचक्रान्तरं यथा। विह्वलाभ्यां च नेत्राभ्याम् अपश्यन्निव भूमिपः कृच्छ्रद्धैर्येण संस्तभ्य कैकेयीमिदमब्रवीत्। यस्ते मन्दकृतः पाणिः अग्नौ पापे मया धृतः तं त्यजामि स्वजं चैव तव पुत्रं सह त्वया। प्रयादारजनी देवी सूर्यस्योदयनं प्रति अभिषेकं गुरुजनः त्वरयिष्यति मां ध्रुवम्। रामाभिषेकसंभारै तदर्थमुपकल्पितैः रामः कारयितव्या मे मृतस्य सलिलक्रियाम्। सपुत्रया त्वया नैव कर्तव्या सलिलक्रिया व्याहं दास्य शुभाचारे यदि रामाभिषेचनम्। न शक्तोऽस्म्यहं द्रष्टुं दृष्ट्वा पूर्वं तथा सुगं हतहर्षं निरानन्दं पुनर्जन्म वाङ्मुखम्। तां तथा ब्रुवदस्तस्य
भूमिपस्य महात्मनः प्रभादा शर्वरी पुण्या चन्द्रनक्षत्रशालिनी तदह पापसमाचार कैकेयी पार्थिवं पुनः उवाच परुषं वाक्यं वाक्यज्ञारोषमूर्जितम् किमिदं भाषसे राजन् वाक्यमङ्गरुजोपमम् आनाययितुमक्लिष्टं पुत्रं राममिहार्हसि स्थाप्य राज्ये मम सुदं कृत्वा रामं वनेचरं निसपत्नां च मां कृत्वा कृतकृत्यो भविष्यसि स नुन्नैव तीक्ष्णेन प्रदोदेन हयोतमः राजा प्रचोदितो भीक्ष्णं कैकेयीमिदमब्रवीत् धर्मबन्धेन बद्धोऽस्मि नष्टां च मम चेतना ज्येष्ठं पुत्रं प्रियं रामं द्रष्टुमिच्छामि धार्मिकम् ततः प्रभातां रजनीम् उदिते च दिवाकरे पुण्ये नक्षत्रयोगे च मुहूर्ते च समागते वसिष्ठो गुणसम्पन्नः शिष्यै परिसमावृतः उपसङ्गृह्य सम्भारान् प्रविवेश पुरोतमम् सिक्तसम्मार्जितपदां पदागोत्तमभूषितां विचित्रकुसुमाकीर्णां नानास्रग्भिर्विभूषिताम् संहृष्टमनुजोपेदां समृद्धविवनापणां महोत्सवसमाकीर्णां राघवार्ते समुत्सुकाम् चन्दनागरुदूभैश्च सर्वतः परिधूपितां तां पुरीं समधिक्रम्य पुरन्दरपुरोपमाम् ददर्शान्तःपुरं श्रेष्ठं नानाद्विजगणायुधं पौरजानपदाकीर्णं ब्राह्मणैरुपशोभितम् यज्ञविद्भिः सुसम्पूर्णं सदस्यै परमद्विजैः तदन्तःपुरमासाद्य व्यतिचक्रामतं जनं वसिष्ठः परमप्रीतः परमर्षिविवेश च सत्त्वपश्यद्दिनिष्क्रान्तं सुमन्त्रं नाम सारथिं द्वारे मनुजसिंहस्य सचिवं प्रियदर्शनम् तमुवाच महातेजाः सूतपुत्रं विशारदं वसिष्ठक्षिप्रमाचक्ष्व नृपतेर्मामिहागतम् इमे गङ्गोदगघटाः समुद्रेभ्यश्च काञ्चनाः औदम्बरं भद्रपीडम् अभिषेकार्थमाहृतम् सर्वबीजानि गन्धाश्च रत्नानि विविधानि च चौद्रं दधिकृतं लाजा दर्भासु मनसः पयः अष्टौ च कन्यारुचिरा मत्तश्च वरवारणः चतुरश्वो रथः श्रीमान् निस्त्रिंशो धनुरुत्तमम् वाहनं नरसंयुक्तं छत्रं च शशिसन्निभं श्वेते च वालव्यजने
भृङ्गारश्च हिरण्मयः हेमदामविनद्धश्च ककुत्मान् पाण्डुरो वृषः केसरी च चतुर्दंष्ट्रो हरिश्रेष्ठो महाबलः सिंहासनं व्याघ्रतनुः समिद्धश्च हुदाशनः सर्ववादित्रसङ्घाश्च वेश्यासलङ्कृता स्त्रियः आचार्या ब्राह्मणा गावः पुण्याश्च मृगपक्षिणः पौरजानपदश्रेष्ठ नैगमासगणैः सह एते चान्ये च बहवः प्रीयमाणा प्रियं वदाः अभिषेकाय रामस्य सह तिष्ठति पार्थिवैः त्वरयस्व महाराजं यदा समुदिदहनि पुण्ये नक्षत्रयोगे च रामो राज्यमवाप्नुयात् इति तस्य वचः श्रुत्वा सूतपुत्रो महात्मनः सुवनृपति शार्दूलं प्रविवेश निवेशनम् तं तु पूर्वोदितं वृद्धं द्वारस्थाराजसम्मदं न शोकरभिसंरोद्धुं राज्ञः प्रियचिकीर्षवः समीपस्थितो राज्ञः तामवस्थामजज्ञिवान् वाग्भिः परमतुष्टाभिः अभीष्टोदुं प्रचक्रमे तदसूदो यथा कालं पार्थिवस्य निवेशने सुमन्द्रः प्राञ्जलिर्भूत्वा तुष्टाव जगदीपतिम् यथा नन्दति तेजस्वी सागरो भास्करो जये प्रीदः प्रीदेन मनसा तदानन्दघनस्वतः इन्द्रमस्यां तु वेलायाम् अभितुष्टावमातलिः सोजय दानवान् सर्वान् तथा त्वां बोधयाम्यहम् वेदाः सहाङ्गविद्याश्च यथा ह्यात्मभुवं प्रभुं ब्रह्माणं बोधयन्त्यद्य तथा त्वां बोधयाम्यहम् आदित्यः सह चन्द्रेण यथा भूदधरां शुभां बोधयत्यद्य पृथिवीं तथा त्वां बोधयाम्यहम् उत्तिष्ठाशु महाराज कृतकौतुकमङ्गल विराजमानो वपुषा मेरुरिव दिवाकरः सोमसूर्यौ च कागुस्थ शिववैश्रवणावपि वरुणश्चाग्निरिन्द्रश्च विजयं प्रदिशन्तु ते गता भगवती रात्रिः अहः शिवमुपस्थितं प्रतिबुद्धस्व राजर्षे कुरु कार्यमनन्तरम् उपतिष्ठति रामस्य समग्रमभिषेचनं पौरजानपदैश्चापि नैगमैस्य कृतात्मभिः
अयं वसिष्ठो भगवान् ब्राह्मणैः सह तिष्ठति क्षिप्रमाज्ञाप्यदां राजन् राघवस्याभिषेचनम्। यथा ह्यपालाः पशवो यथा सेना ह्यनायका यथा चन्द्रं विना रात्रि यथा गावो विना वृषम् एवं हि भवदा राष्ट्रं यत्र राजा न दृश्यते। इति तस्य वचः श्रुत्वा सान्ध्वपूर्वमिवार्धवत् अभ्यकीर्य दशोकेन भूय एव महीपतिः। तदस्य राजा तं सूदं सन्नहर्षसुदं प्रति शोकरक्तेक्षणः श्रीमान् उद्विक्षुवाच धार्मिकः। वाक्यैस्तु खलु मर्माणि मम भूयो निकृन्तसि। सुमन्द्रः करुणं श्रुत्वा दृष्ट्वा दीनं च पार्थिवं प्रगृहीताञ्जलिः किञ्चित् तस्माद्देशादभाक्रमत्। यदा वक्तुं स्वयं दैन्या न शशाक महीपतिः तदा सुमन्द्रं मन्द्रज्ञा कैकेयी प्रत्युवाचः। सुमन्द्रराजा रजनीं रामहर्षसमुत्सुकः प्रजागर परिश्रान्तो निद्राया वशमीहिवान्। तद्गच्छत्वरिदं सूद राजपुत्रं यशस्विनं राममानय भद्रं ते नात्र कार्या विचारणम्। समन्यमानः कल्याणं हृदयेन ननन्द च निर्जगाम च सम्प्रीत्या तुरिदो राजशासनात्। समन्द्रश्चिन्तयामास तुरिदं चोदितस्तया व्यक्तं रामाभिषेकार्थम् इहायास्यदि धर्मभाक्। इति सूदो मतिं कृत्वा हर्षेण महदावृतः निर्जगाम महाबाहु राघवस्य दिदृक्षय। सागरहृदसङ्काशात् सुमन्द्रोन्दपुराजुभात् निष्क्रम्य जनसम्बाधं ददर्श द्वारमग्रतः। ततः पुरस्तात् साहसा विनिसृतो महीपतिं द्वारगतान् विलोकयन् ददर्श पौरान् विविधान् महाधनान् उपस्थितान् द्वारमुपेत्य निष्ठितान्।